ॐ श्री गणेशाय नमः। ॐ श्री गुरुवे नमः। ॐ नमः शिवाय। श्री शिव मुख्य सहस्रनाम स्तोत्रम। श्री सदाशिव सहस्रनाम। रुद्रयामल तंत्र। ॐ सौरमंडल मध्यस्थं सांबं संसारभेषजं नीलग्रीवं विरूपाक्षं नमामि शिवम् अव्ययम्। सौरमंडल मध्यस्थं सांबं संसारभेषजं नीलग्रीवं विरूपाक्षं नमामि शिवम् अव्ययम्। विनियोगः न्यासः। ॐ अस्य श्री शिव सहस्रनाम स्तोत्र महामन्त्रस्य शम्भुः ऋषिः अनुष्टुप् छन्दः परमात्मा श्री सदाशिवो देवता महेश्वर इति बीजं गौरी शक्तिः महेश एव संसेव्यः सर्वैरिति कीलकम्। श्री सांब सदाशिव प्रीत्यर्थे मुख्य सहस्रनाम पाठे विनियोगः। ध्यानम्। शान्तं पद्मासनस्थं शशिधरमकुटं पञ्चवक्त्रं त्रिनेत्रं शूलं वज्रं च खड्गं परशुम् अभयदं दक्षभागे वहन्तं नागं पाशं च घण्टां वरडमरुयुतं चाङ्कुशं वामभागे नानालङ्कारयुक्तम् अस्फटिकमणिनिभं पार्वतीशं नमामि। ॐ नमो भगवते रुद्राय। ॐ नमो भगवते रुद्राय। ॐ नमो भगवते रुद्राय। ॐ हिरण्यबाहुः सेनानिर्दिक्पतिस्तरुराट् हरिकेशः पशुपतिर्महान् सस्पिञ्जरो मृडः विव्याधिबभ्लूषः श्रेष्ठः परमात्मा सनातनः सर्वान्नराट् जगत्कर्ता पुष्टेशो नन्दिकेश्वरः आततावी महारुद्रः संसारास्त्रः सुरेश्वरः उपवीतिरहन्त्यात्मा क्षेत्रेषु वननायकः रोहितः अस्थपतिः सूतो वाणिजो मन्त्रिरुन्नतः वृक्षेशो हुतभुग्देवो भुवन्तिर्वारिवस्कृतः उच्चैर्घोषो घोररूपः पत्तीशः पाशमोचकः ओषधीशः पञ्चवक्त्रः कृत्सन्वीतो भयानकः सहमानः स्वर्णरेताः निव्याधिर्निरुपप्लवः आव्याधिनीशः ककुभो निषङ्गी स्तेन रक्षकः मंत्रात्मा तस्कराध्यक्षो वंचकः परिवंचकः अरण्येशः परिचरो निचेरुः अस्तायुरक्षकः
प्रकृन्तेशो गिरिचरः कुलुञ्चेशो गुहेष्टदः भवः शर्वो नीलकण्ठः कपर्दी त्रिपुरान्तकः व्युप्तकेशो गिरिशयः सहस्राक्षः सहस्रपात् शिपिविष्टश्चन्द्रमौलिर्हरस्वो मिढुष्टमो अनघः वामनो व्यापकः शूलिवर्षियान् अजडो अननुः ऊर्व्यः सूर्म्यो अग्र्यः शेभ्यः प्रथमः पावकाकृतिः आचारस्तारकस्तारो अवस्वन्नयो अनन्तविग्रहः द्वीप्यः स्रोतस्य ईशानो धूर्यो गव्ययनो यमः पूर्वजो अपरजो ज्येष्ठः कनिष्ठो विश्वलोचनः अपगल्भो मध्यमोर्म्यो जघन्यो बुध्न्यः प्रभुः प्रतिसर्यो अनन्तरूपः सोऽभ्यो याम्यो सुराश्रयः खल्यो उर्वरयो अभयः क्षेम्यः श्लोक्यः पथ्यो नभो अग्रणीः वन्यो अवसान्यः पूतात्मा श्रवः कक्ष्यः प्रतिश्रवः आशुषेनो महासेनो महावीरो महारथः शूरो अतिघातको वर्मी वरूथी बिल्मिरुद्यतः श्रुतसेनः श्रुतः साक्षी कवची वष्कृतवशी आहनन्यो अनन्यनाथो दुन्दुभ्यो अरिष्टनाशकः धृष्णुः प्रमीश इत्यात्मा वदान्यो वेदसम्मतः तीक्ष्णेषु पाणिः प्रहितः स्वायुधः शस्त्रवित्तमः सुधन्वान् सुप्रसन्नात्मा विश्ववक्त्रः सदा गतिः श्रुत्यः पथ्यो विश्वबाहुः काट्यो नीप्यो शुचिस्मितः सोऽद्यः सरस्यो वैशन्तो नाद्यः कूप्यो ऋषिर्मनुः सर्वो वर्ष्यो वर्षरूपः कुमारः कुशलो अमलः मेघ्यो अवर्ष्यो अमोघशक्तिः विद्युत्यो अमोघविक्रमः दुरासदो दुराराध्यो निर्द्वन्द्वो दुःसहर्षभः ईघ्रियः क्रोधशमनो जातुकर्णः पुरुष्टुतः आतप्यो वायुरजरो वात्यः कात्यायनी प्रियः वास्तव्यो वास्तुपोर्शम्यो विश्वमूर्धा वसुप्रदः सोमस्ताम्रो अरुणः शङ्गः रुद्रः सुखकरः सुकृत् उग्रो अनुग्रो भीमकर्मा भीमो भीमपराक्रमः अग्रे वधो हनीयात्मा हन्ता दूरे वधो वधः शम्भुर्मयो भवो नित्यः शङ्करः कीर्तिसागरः मयस्करः शिवतरः खण्डपरशुरअजः शुचिः तीर्थ्यः कूल्यो अमृताधीशः पार्यो अवार्यो अमृताकरः
शुद्धः प्रातरणो मुख्यः शुद्धपाणिरलोलुपः उच्च उत्तरणस्तार्यस्तार्यज्ञस्तार्यहृद्गतिः उच्च उत्तरणः तार्यः तार्यज्ञः तार्यहृद्गतिः आतार्यः सारभूतात्मा सारग्राही दुरत्ययः आलाद्यो मोक्षदः पथ्यो अनर्थः सत्यसङ्गरः शशप्यः फेन्यः प्रवाहयोढासिकत्यः सैकताश्रयः इरिण्यो ग्रामणीः पुण्यः शरण्यः शुद्ध शासनः वरेण्यो यज्ञपुरुषो यज्ञेशो यज्ञनायकः यज्ञकर्ता यज्ञभोक्ता यज्ञविघ्नविनाशकः यज्ञकर्मफलाध्यक्षो यज्ञमूर्तिरनातुरः प्रपथ्यः किंशिलो गेह्यो गृहयस्तल्पयो धनाकरः पुलस्त्यः क्षयणो गोष्ठयो गोविन्दो गीतसत्क्रियः हृदयो हृद्यो गह्वरेष्ठः प्रभाकरः निवेश्यो नियतो अयन्तापान् सव्यः सम्प्रतापनः शुष्क्यो हरित्यो अपूतात्मा रजस्यः सात्विकप्रियः लोप्यो लप्यः पर्णशद्यः पर्णयः पूर्णः पुरातनः भूतो भूतपतिर्भूपो भूधरो भूधरायुधः भूतसंघो भूतमूर्तिर्भूतः भूतिभूषणः मदनो मादको माद्यो मदहा मधुरप्रियः मधुरमधुकरः क्रूरो मधुरो मदनान्तकः निरञ्जनो निराधारो निर्लुप्तो निरुपाधिकः निष्प्रपञ्चो निराकारो निरीहो निरुपद्रवः सत्त्वः सत्त्वगुणोपेतः सत्त्ववित् सत्त्ववित्प्रियः सत्त्वनिष्ठः सत्त्वमूर्तिः सत्त्वेशः सत्त्ववित्तमः समस्तजगदाधारः समस्तगुणसागरः समस्तदुःखविध्वंसी समस्तानन्दकारणः रुद्राक्षमालाभरणो रुद्राक्षप्रियवत्सलः रुद्राक्षवक्षा रुद्राक्षरूपो रुद्राक्षपक्षकः विश्वेश्वरो वीरभद्रः सम्राट् दक्षमखान्तकः विघ्नेश्वरो विघ्नकर्ता गुरुर्देवः शिखामणिः भुजगेन्द्रलसत्कण्ठो भुजङ्गाभरणप्रियः भुजङ्गविलसत्कर्णो भुजङ्गवलयावृतः मुनिवन्द्यो मुनिश्रेष्ठो मुनिवृन्दनिषेवितः मुनिहृत्पुण्डरीकस्थो मुनिसङ्घैकजीवनः मुनिमृग्यो वेदमृग्यो मृगहस्तो मुनीश्वरः मृगेन्द्रचर्मवसनो नरसिंहनिपातनः
मृत्युञ्जयो मृत्युर्मृत्युरपमृत्युविनाशकः दुष्टमृत्युरदुष्टेष्टः मृत्युहा मृत्युपूजितः ऊर्ध्वो हिरण्यः परमो निधनेशो धनाधिपः यजुर्मूर्तिः साममूर्तिः रिङ्गमूर्तिर्मूर्तिवर्जितः व्यक्तो व्यक्ततमो अव्यक्तो व्यक्ताव्यक्तस्तमो जवी लिङ्गमूर्तिरलिङ्गात्मा लिङ्गालिङ्गात्मविग्रह ग्रह ग्रहो ग्रहाधारो ग्रहाकारो ग्रहेश्वरः ग्रहकृद् ग्रहभिद् ग्राही ग्रहो ग्रहविलक्षणः कल्पाकारः कल्पकर्ता कल्पलक्षण तत्परः कल्पो कल्पाकृतिः कल्पनाशकः कल्पकल्पकः परमात्मा प्रधानात्मा प्रधानपुरुषः शिवः वेद्यो वैद्यो वेद वेद्यो वेद वेदान्तसंस्तुतः वेदवक्त्रो वेदजिह्वो विजिह्वो जिह्वनाशकः कल्याणरूपः कल्याणः कल्याणगुणसंश्रयः भक्तकल्याणदो भक्तकामधेनुः सुराधिपः पावनः पावको वामो महाकालो मदापः घोरपातकदावाग्निर्दवभस्मकणप्रियः अनन्तसोम सूर्याग्निमण्डलप्रतिमप्रभः जगदेकप्रभुः स्वामी जगद्वन्द्यो जगन्मयः जगदानन्ददो जन्म जरामरणवर्जितः खट्वांगी नीतिमान् सत्यो देवतात्मा आत्मसंभवः कपालमालाभरणः कपाली विष्णुवल्लभः कमलासन कालाग्निः कमलासनपूजितः कालाधीशस्त्रिकालज्ञो दुष्टविग्रहवारकः नाट्यकर्ता नटपरो महानाट्यविशारदः विराटरूपधरो धीरो वीरो वृषभवाहनः वृषांको वृषभाधीशो वृषात्मा वृषभध्वजः महोन्नतो महाकायो महावक्षा महाभुजः महास्कन्धो महाग्रीवो महावक्त्रो महाशिराः महाहनुर्महादंष्ट्रो महदोष्ठो महोदरः सुन्दरभ्रूः सुनयनः सुललाटः सुकन्दरः सत्यवाक्यो धर्मवेत्ता सत्यज्ञः सत्यवित्तमः धर्मवान् धर्मनिपुनो धर्मो धर्मप्रवर्तकः कृतज्ञः कृतकृत्यात्मा कृतकृत्यः कृतागमः कृत्यवित् कृत्यविच्श्रेष्ठः कृत्यवित् श्रेष्ठः कृतज्ञ प्रियकृत्तमः व्रतकृद् व्रतविच् श्रेष्ठो व्रतवित् श्रेष्ठो व्रतविद्वान् महाव्रती व्रतप्रियो व्रताधारो व्रताकारो व्रतेश्वरः
अतिरागी वीतरागी रागहेतुर्विरागवित् रागघ्नो रागशमनो रागदो रागी रागवित् विद्वान् विद्वत्तमो विद्वज्जनमानस संश्रयः विद्वज्जनाश्रयो विद्वज्जनस्तव्यपराक्रमः नीतिकृन्नीति विन्नीति प्रदाता नीतिवित्प्रियः विनीतवत्सलो नीतिस्वरूपो नीतिसंश्रयः क्रोधवित् क्रोधकृत् क्रोधीजनकृत् क्रोधरूपधृक् सक्रोधः क्रोधः क्रोधीजनः क्रोधकारणः गुणवान् गुणविच्च श्रेष्ठो गुणवित् श्रेष्ठो निर्गुणो गुणवित् प्रियः गुणाधारो गुणाकारो गुणकृद् गुणनाशकः वीर्यवान् वीर्यविच्च श्रेष्ठो वीर्यविद् वीर्यसंश्रयः वीर्यवान् वीर्यवित् श्रेष्ठो वीर्यविद् वीर्यसंश्रयः वीर्याकारो वीर्यकरो वीर्यः वीर्यवर्धकः कालवित् कालकृत् कालो बलकृद् बलविद् बली मनोन्मनो मनोरूपो बलप्रमथनो बलः विश्वप्रदाता विश्वेशो विश्वमात्रैकसंश्रयः विश्वकारो महाविश्वो विश्वो विशारदः। पाठांतर विद्या प्रदाता विद्येशो विद्यामात्रैकसंश्रयः विद्याकारो महाविद्यो विद्यो विशारदः। वसन्तकृद् वसन्तात्मा वसन्तेशो वसन्तदः ग्रीष्मात्मा ग्रीष्मकृद् ग्रीष्मवर्धको ग्रीष्मनाशकः प्रावृत्तकृत् प्रावृडाकारः प्रावृत्तकालप्रवर्तकः प्रावृत्तप्रवर्धकः प्रावृन्नाथः प्रावृड्विनाशकः शरदात्मा शरद्धेतुः शरत्कालप्रवर्तकः शरन्नाथः शरत्कालनाशकः शरदाश्रयः हिमस्वरूपो हिमदो हिमहा हिमनायकः शैशिरात्मा शैशिरेशः शैशिरर्तुप्रवर्तकः प्राच्यात्मा दक्षिणाकारः प्रतीच्यात्मोत्तराकृतिः आग्नेयात्मा निरीतिशो वायव्यात्मेशनायकः प्राच्यात्मा दक्षिणाकारः प्रतीच्यात्मा उत्तराकृतिः आग्नेयात्मा निरीतिशो वायव्यात्मा ईशनायकः ऊर्ध्वाधः सुदिगाकारो नानादेशैकनायकः सर्वपक्षी मृगाकारः सर्वपक्षी मृगाधिपः सर्वपक्षी मृगाधारो मृगाद्युत्पत्तिकारणः मृगाद्य उत्पत्तिकारणः जीवाध्यक्षो जीववन्दयो जीवविज्ज जीवरक्षकः
जीवकृज जीवहा जीव जीवनो जीव संश्रयः ज्योतिः स्वरूपो विश्वात्मा विश्वनाथो वियत्पतिः वज्रात्मा वज्रहस्तात्मा वज्रेशो वज्रभूषितः कुमारगुरुरीशानो गणाध्यक्षो गणाधिपः पिनाकपाणिः सूर्यात्मा सोम सूर्याग्निलोचनः अपायरहितः शान्तो दान्तो दमयिता दमः ऋषिः पुराणपुरुषः पुरुषेशः पुरन्दरः कालाग्निरुद्रः सर्वेशः शमरूपः शमेश्वरः प्रलयानलकृद् दिव्यः प्रलयानलनाशकः त्र्यम्बको अरिषड्वर्गनाशको धनदप्रियः अक्षोभ्यः क्षोभरहितः क्षोभदः क्षोभनाशकः सदम्भो दम्भरहितो दम्भदो दम्भनाशकः कुन्देन्दुशङ्खधवलो भस्मोद्धूलितविग्रहः भस्मोद्धूलितविग्रहः भस्मधारण हृष्टात्मा तुष्टिः पुष्टयरिसूदनः आस्थानुर्दिगम्बरो भर्गो भगनेत्रभिद् उद्यमः त्रिकाग्निः कालकालाग्निरद्वितीयो महायशाः सामप्रियः सामवेत्ता सामगः सामगप्रियः धीरो दातो महाधीरो धैर्यदो धैर्यवर्धकः लावण्यराशिः सर्वज्ञ सुबुद्धिर्बुद्धिमान् वरः तुम्बवीनः कम्बुकण्ठः शम्बरारिनिकृन्तनः शार्दूलचर्मवसनः पूर्णान्दो जगत्प्रियः जयप्रदो जयाध्यक्षो जयात्मा जयकारणः जंगमा जंगमाकारो जगद उत्पत्तिकारणः जगद्रक्षाकरो वश्यो जगत् प्रलयकारणः पूषदन्तभिद् उत्कृष्टः पञ्चयज्ञः प्रभञ्जकः अष्टमूर्तिर्विश्वमूर्तिरतिमूर्तिरमूर्तिमान् कैलासशिखरावासः कैलासशिखरप्रियः भक्तकैलासदः सूक्ष्मो मर्मज्ञः सर्वशिक्षकः सोमः सोमकलाकारो महातेजा महातपाः हिरण्यशंश्रुरानन्दः स्वर्णकेशः सुवर्णदृक् हिरण्यशंश्रुरानन्दः स्वर्णकेशः सुवर्णदृक् ब्रह्मा विश्वश्रीगुर्वीशो मोचको बन्धवर्जितः स्वतन्त्रः सर्वमन्त्रात्मा द्युतिमान् अमितप्रभः पुष्कराक्षः पुण्यकीर्तिः पुण्यश्रवणकीर्तनः पुण्यमूर्तिः पुण्यदाता पुण्यफलप्रदः सारभूतः स्वरमयो रसभूतो रसाश्रयः
ओंकारः प्रणवो नादो प्रणतार्ति प्रभञ्जनः निकट अस्थो अतिदूरस्थो वशी ब्रह्माण्डनायकः मन्दारमूलनिलयो मन्दारकुसुमावृतः वृन्दारकप्रियतमो वृन्दारकवरार्चितः श्रीमान् अनन्तकल्याणपरिपूर्णो महोदयः महोत्साहो विश्वभोक्ता विश्वासापरिपूरकः सुलभो असुलभो लभ्यो अलभ्यो लाभप्रवर्धकः लाभात्मा लाभदो वक्ता द्युतिमान् अनसूयकः ब्रह्मचारी दृढाचारी देवसिंहो धनप्रियः वेदपो देवदेवेशो देवदेवोत्तमोत्तमः देवदेव उत्तमोत्तमः बीजराजो बीजहेतुर्बीजदो बीजवृद्धिदः बीजाधारो बीजरूपो निर्बीजो बीजनाशकः परापरेशो वरदः पिङ्गलो अयुग्मलोचनः पिङ्गलाक्षः सुरगुरुः सुरगुरुप्रियः युगावहो युगाधीशो युगकृद्युगनाशकः कर्पूरगौरो गौरीशो गौरीगुरुगुहाश्रयः धूर्जटिः पिङ्गलजटो जटामण्डलमण्डितः मनोजवो जीवहेतुर् अन्धकासुरसूदनः लोकबन्धुः कलाधारः पाण्डुरः प्रमथाधिपः अव्यक्तलक्षणो योगी योगीशो योगपुङ्गवः श्रितावासो जनावासः सुरवासः सुमण्डलः भववैद्यो योगी वैद्यो योगी सिंहहृदासनः उत्तमो अनुत्तमो अशक्तः कालकण्ठो विषादनः आशास्यः कमनीयात्मा शुभः सुन्दरविग्रहः भक्तकल्पतरुः स्तोता अस्तव्यः स्तोत्रवरप्रियः अप्रमेय गुणाधारो वेदकृद्वेदविग्रहः कीर्त्याधारः कीर्तिकरः कीर्तिर्हेतुरहेतुकः अप्रधृष्यः शान्तभद्रः कीर्तिस्तंभो मनोमयः भूषयो अन्नमयो अभोक्ता महेशवासो महीतनुः विज्ञानमय आनन्दमयः प्राणमयो अन्नदः सर्वलोकमयो यष्टाधर्मा धर्मप्रवर्तकः अनिर्विण्णो गुणग्राही सर्वधर्मफलप्रदः दयासुधा आर्द्रनयनो निराशीरपरिग्रहः परार्थवृत्तिर्मधुरो मधुरप्रियदर्शनः मुक्तादां परितांगो निःसंगो मंगलाकरः सुखप्रदः सुखाकारः सुखदुःखविवर्जितः विशृङ्खलो जगत्कर्ता जित सर्वः पितामहः
अनपायो अक्षयो मुण्डीसुरूपो रूपवर्जितः अतीन्द्रियो महामायो मायावी विगतज्वरः अमृतः शाश्वतः शान्तो मृत्युहामूकनाशनः महाप्रेतासनासीनः पिशाचानुचरावृतः अर्थ महाप्रेतासन आसीनः पिशाचा अनुचर आवृतः गौरीविलास सदनो नानागान विशारदः विचित्रमाल्यवसनो दिव्यचन्दनचर्चितः विष्णुब्रह्मादिवन्द्याङ्घ्रिः सुरासुरनमस्कृतः किरीटलेढीफालेन्दुर्मणिकङ्कणभूषितः रत्नाङ्गदाङ्गो रत्नेशो रत्नरञ्जितपादुकः नवरत्नगणोपेतकिरीटी रत्नकञ्चुकः नानाविधानेकरत्नलसत्कुण्डलमण्डितः दिव्यरत्नगणाकीर्णकण्ठाभरणभूषितः अर्थ दिव्यरत्नाकीर्णकण्ठाभरणभूषितः गलव्यालमणिर्नासापुटभ्राजितमौक्तिकः रत्नाङ्गुलीयविलसत्करशाखानखप्रभः रत्नभ्राजद्धेमसूत्रलसत्कटितटः पटुः वामाङ्कभागविलसत्पार्वतीवीक्षणप्रियः लीलावलम्बितवपुर्भक्तमानसमन्दिरः मन्दमन्दारपुष्पौघलसद्वायुनिषेवितः कस्तूरीविलसत्फालो दिव्यवेशविराजितः दिव्यदेहप्रभाकूटसन्दीपितदिगन्तरः देवासुरगुरुस्तव्यो देवासुरनमस्कृतः हस्तराजत्पुण्डरीकः पुण्डरीकनिभेक्षणः सर्वाशास्य गुणोऽमेयः सर्वलोकेष्टभूषणः सर्वेष्टदाता सर्वेष्टः स्फुरन्मङ्गलविग्रहः अविद्यालेशरहितो नानाविद्यैकसंश्रयः मूर्तिभवः कृपापूरो भक्तेष्टफलपूरकः सम्पूर्णकामः सौभाग्यनिधिः सौभाग्यदायकः हितैषी हितकृत सौम्यः परार्थैकप्रयोजनः शरणागतदीनार्तपरित्राणपरायणः जिष्णुर्नेता वषट्कारो भ्राजिष्णुर्भोजनं हविः भोक्ता भोजयिता जेता जितारिर्जितमानसः अक्षरः कारणं क्रुद्धः समरः शारदप्लवः आज्ञापकेच्छो गम्भीरः कविर्दुःस्वप्ननाशकः पञ्चब्रह्मसमुत्पत्तिः क्षेत्रज्ञः क्षेत्रपालकः व्योमकेशो भीमवेशो गौरीपतिरनामयः
भवाब्धितरणोपायो भगवान् भक्तवत्सलः वरो वरिष्ठो नेदिष्ठः प्रियः प्रियदवः सुधीः यन्तायविष्ठः छोदिष्ठो अस्थविष्ठो यमशासकः हिरण्यगर्भो हेमांगो हेमरूपो हिरण्यदः ब्रह्मज्योतिरनावेक्ष्यश्चामुण्डा जनको रविः मोक्षार्थी जनसंसेव्यो मोक्षदो मोक्षनायकः महाशमशाननिलयो वेदाश्वो भूरथः स्थिरः मृगव्याधो चर्मधामा प्रच्छन्नः स्फटिकप्रभः सर्वज्ञः परमार्थात्मा ब्रह्मानन्दाश्रयो विभुः महेश्वरो महादेवः परब्रह्म सदाशिवः श्रीपरब्रह्म सदाशिव ॐ नम इति। ॐ नमो भगवते रुद्राय। इसके बाद शिव सहस्त्रनाम में उत्तर पीठिका का भाग प्रारंभ हो जाता है। इस सहस्त्रनाम से संबंधित पूर्व पीठिका और उत्तर पीठिका फलश्रुति आदि वीडियो के प्रथम भाग में दे दी गई है। इसे पूरी तरह से अच्छी तरह से समझने के लिए दोनों भाग को अवश्य ही देखें। श्री सदाशिव सहस्त्रनाम मुख्य नाम पाठ रुद्रयामल तंत्र। ओम।